ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ವರ್ಷಕ್ಕೆ ಒಮ್ಮೆ ಅಥವಾ ಎರಡು ಬಾರಿ ಮಾತ್ರ ಈ ರೀತಿಯ ಮಂಗಳವಾರ ಬರ್ತದೆ. ಯಾಕಂದ್ರೆ ಇವತ್ತು ಮಂಗಳವಾರದ ದಿನ ಅಷ್ಟಮಿ ತಿಥಿ ಬಂದಿದೆ. ಅಷ್ಟಮಿ ಹಾಗೂ ಮಂಗಳವಾರ ಎರಡೂ ಕೂಡ ದುರ್ಗಾದೇವಿಯನ್ನು ಆರಾಧಿಸುವ ದಿನ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಸಪ್ತಮಾತೃಕೆ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಒಂದು ಅಪರೂಪದ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ವೈಷ್ಣವಿ ತಾಯಿ ಸಪ್ತಮಾತೃಕೆಯರಲ್ಲಿ ಒಬ್ಬರು. ಈ ಅಪರೂಪದ ಮಂಗಳವಾರ ನಾವು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ವೈಷ್ಣವಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ಹತ್ತಿರವೂ ಬರುವುದಿಲ್ಲ. 5 ಕೋಟಿ ಪಟ್ಟು ಹೆಚ್ಚು ಫಲ ಸಿಗ್ತದೆ, ಸುಖ ಸಮೃದ್ಧಿ ದೊರೆಯುತ್ತದೆ, ಹಣದ ಕೊರತೆ ದೂರವಾಗ್ತದೆ ಮತ್ತು ವರ ಅಂದರೆ ಮನೋ ಅಭಿಲಾಷೆಗಳು ಈಡೇರ್ತವೆ. ಇವತ್ತು ಬ್ರಹ್ಮಯೋಗ ಹಾಗೂ ಇಂದ್ರಯೋಗಗಳು ಕೂಡ ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಈ ಯೋಗಗಳಿಂದ ವಿದ್ಯೆ, ಬುದ್ಧಿ, ಜ್ಞಾನ ಮತ್ತು ಪ್ರೌಢತೆ ವೃದ್ಧಿಯಾಗ್ತದೆ, ನಾಯಕತ್ವದ ಗುಣ ದೊರೆಯುತ್ತದೆ ಹಾಗೂ ವೈಭವ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಸಪ್ತಮಾತೃಕೆಯರ ಹೆಸರನ್ನು ತಿಳ್ಕೊಳ್ಳುವ. ಹೆಸರುಗಳು ಹೀಗಿವೆ: ಬ್ರಹ್ಮಾಣಿ, ಮಹೇಶ್ವರಿ, ಕೌಮಾರಿ, ವೈಷ್ಣವಿ, ವಾರಾಹಿ, ಇಂದ್ರಾಣಿ ಹಾಗೂ ಚಾಮುಂಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇದರಲ್ಲಿ ಯಾವುದು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಹೆಸರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ಮುರುಗನ್. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸುರೇಶ್ ಶೆಣೈ. ಸುರೇಶ್ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ವೈಷ್ಣವಿ ತಾಯಿ ಯಾವ ತಾಯಿಯ ರೂಪ? ಎ ಶಾರದಾ ತಾಯಿ, ಬಿ ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿ, ಸಿ ಶ್ರೀದುರ್ಗೆ ತಾಯಿ, ಡಿ ಶ್ರೀಗಂಗೆ ತಾಯಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ವೈಷ್ಣವಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ ಚತುರ್ಬಾಹುಶ್ಚ ವರದಾ ಶಂಖಚಕ್ರ ಗದಾಧರಾ. ಓಂ ಶ್ರೀ ವೈಷ್ಣವ್ಯೈ ನಮಃ. ವೈಷ್ಣವಿ ವಿಷ್ಣು ಸದೃಶಿ ಗರುಡೋಪರಿ ಸಂಸ್ಥಿತಾ चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः। वैष्णवी विष्णुसदृशी गरुडोपरि संस्थिता। चतुर्बाहुश्च वरदा शङ्खचक्रगदाधरा। ॐ श्री वैष्णव्यै नमः।